सूर्यस्तोत्रम्। ब्रह्मोवाच नामभिसंस्तुतो देवो यैरर्कः परितुष्यति तानि ते कीर्तयाम्येष यथा वदनुपूर्वशः। अथ श्री सूर्यस्तोत्रम्। नमः सूर्याय नित्याय रवैर्काय भानवे भास्कराय मतंगाय मार्तण्डाय विवस्वते आदित्यायादिदेवाय नमस्ते रश्मिमालिने दिवाकाराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसंभव नमो गोपतये नित्यं दिशांच पतये नमः। नमो धात्रे विधात्रे च अर्यम्णे वरुणाय च उष्णे भगाय मित्राय पर्जन्यायांशवे नमः। नमो हितकृते नित्यं धर्माय तपनाय च हरये हरिताश्वाय विश्वस्य पतये नमः। विष्णवे ब्रह्मणे नित्यं त्र्यम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै हि नमस्तुभ्य मेकचक्ररथाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः। हिताय सर्वभूतानां शिवायार्तिहराय च नमः पद्मप्रबोधाय नमो वेदादिमूर्तये काधिजाय नमस्तुभ्यं नमस्तारासुताय च भीमजाय नमस्तुभ्यं पावकाय च वै नमः। धिषणाय नमो नित्यं नमः कृष्णाय नित्यदा नमोऽस्त्वदितिपुत्राय नमो लक्ष्याय नित्यशः। एतान्यादित्यनामानि मया प्रोक्तानि वै पुरा आराधनाय देवस्य सर्वकामेन सुव्रता। सायं प्रातः शुचिर्भूत्वा यः पठेत् सुसमाहितः स प्राप्नोत्यखिलान् कामान् यथाहं प्राप्तवान् पुरा। प्रसादात् तस्य देवस्य भास्करस्य महात्मनः श्रीकामः श्रियमाप्नोति धर्मार्थी धर्ममाप्नुयात्। आतुरो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। राज्यार्थी राज्यमाप्नोति कामार्थी काममाप्नुयात्। एतज्जप्यं रहस्यं च
सन्ध्योपासनमेव च एतेन जपमात्रेण नरः पापात् प्रमुच्यते। श्री सूर्यस्तोत्रम् सम्पूर्णम्।